श्रीगुरुभ्यो नमः। षोडशगणपतिस्तवम्। प्रथमो बालविघ्नेशो द्वितीयस्तरुणो भवेत्, तृतीयो भक्तविघ्नेशश्चतुर्थो वीरविघ्नपः, पञ्चमः शक्तिविघ्नेशः, षष्ठो ध्वजगणाधिपः, सप्तमः सिद्धिरुद्दिष्टः, उच्छिष्टश्चाष्टमः स्मृतः, नवमो विघ्नराजः स्यात्, दशमः क्षिप्रनायकः, हेरम्बश्चैकादशः स्यात्, द्वादशो लक्ष्मीनायकः, त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः, नृत्ताख्यः पञ्चदशः स्यात्, षोडशश्चोर्ध्वनायकः। एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं, त्रिसन्ध्यं यः पठे नित्यं स सुखी सर्वतो जयी, तस्य विघ्नाः पलायन्ते वैनतेयाद्यधोरगाः, गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। इति षोडशगणपतिस्तवं सम्पूर्णं शुभम्।